Vaya Puranam Uttarardham Ekona Trimsho Dhyayah Chandra Vamsha Kirtanam Sota Vacha Somasyato Buddhaputra Buddhasyato Pururavah Tejasvi Danashilascha Yajva Vipula Dakshinah Brahmavadi Parakrantah Shatrudhir Yudhi Durjayah Aharta Chagnihotrasya Yajvanancha Dadomahim Satyavak Karma Buddhischa Kanta Sambhruta Maitunah Ativa putro lokesho rupena pratimo bhavat Tam brahma vadinam dantam dharmajyam satya vadinam Urvashe varayamasa hitva manam yashasvini Taya saha vasadraja dasha varshani chashtacha Sapta shat sapta chashtau cha dasha chashtau cha viryavan Vane chaitra rate ramye tata manda kinitate Alakayam Vishalayam Nandaneche Vanottame Gandamadana Padesho Merushrange Nagottame Uttaramsha Kuron Prapya Kalapagrama Mevacha Yeteshu vana sukyeshu surayra chariteshu cha Urvashya sahito raja reme paramaya muda Rushaya uchu Gandharva chorvashi devi rajanam manusham katham Devanutsrajya sampraptap tanna brohi bahushruta Sotavacha Brahma shapabhi bhutasa manusham samopastita Ailam tu tambararoha samayena vyavastita Atmana shapa mukshartam niyamam sa chakaratu Anagna darshanan chaiva akamata sahamaitunam Dvaume shoshaya nabhyashe sattavat vyavatishtate Ghruta matram tathaharaha kalame kanto partiva Yadyesha samayo rajan yavat kalancha te drudham Tavat kalanto vatyami yesha na samayakrutaha Tasyastam samayam sarvam sarraja pariya palayat Evam sa chavasattasmin pururavasi bhamini Varshanyata chatushashtim tadbhaktya shapa mohita Urvashe manusham prapta gandharvas chinta yanvita Gandharva uchu Chintayadvam mahabhaga yata satu varangana Agachetu punardevan urvashe swarga bhushana Tato vishvava surnama tatraha vadatambaraha Tayatu samayastatra kriyamano mato nagaha Samayam yut kramatsa vai rajanam tyakshyate yatha
तदहं वच्मि वस्सर्वं यतात्यक्ष्यति सानृपम् सहसा योगमेष्यामि युष्माकं कार्यसिद्धये एवमुक्त्वा गतस्तत्र प्रतिष्ठानं महायशाः सन्निशायामथागम्य मेषमेकं जहार वै मातृवद्वर्तते सा तु मेषयोश्चारुहासिनी गन्धर्वागमनं ज्ञात्वा शयनस्था यशस्विनी राजानमब्रवीत् सा तु पुत्रो मे क्रियतेति वै एवमुक्तो विनिश्चित्य नग्नस्तिष्ठति वै नृपः नग्नं द्रक्ष्यति मां देवी समयो वितथो भवेत् ततो भूयस्तु गन्धर्वा द्वितीयं मेष माददुः द्वितीये पहृते मेषे ऐलं देवी तमब्रवीत् पुत्रो मम हृतो राजन्ननाथाय इव प्रभो एवमुक्तस्तदुत्थाय नग्नो राजा प्रधावितः मेषाभ्यां पदवीं राजन् गन्धर्वैर्व्युत्थितामथ उत्पादिता तु महती माया तद्भवनं महत् प्रकाशितं तु सहसा ततो नग्नमवेक्ष्य सा नग्नं दृष्ट्वा तिरोभूत् सा अप्सरा कामरूपिणी तिरोभूतां तु तां ज्ञात्वा गन्धर्वास्तत्र तावुभौ मेषौ त्यक्त्वा च ते सर्वे तत्रैवान्तर्हिताभवन् उत्सृष्टा उरनौ दृष्ट्वा राजा गृह्यागतप्रभुः अपश्यंस्तां तु वै राजा विललाप सुदुःखितः चचार पृथिवीं चैव मार्गमानस्ततस्ततः अत पश्यच्च तां राजा कुरुक्षेत्रे महाबलः लक्षतीर्थे पुष्करिण्यां बिगाढे नाम्बूनाप्लुतां क्रीडन्तीमप्सरोभिश्च पञ्चभिः शोभनाम् अपश्यत् सा ततः शुभ्रो राजानमविधूरतः उर्वशीता सखी प्राह अयं स पुरुषोत्तमः यस्मिन्नहमवात्सं हि दर्शयामास तं नृपम् तत आविर्बभूवुस्ताः पञ्चचूडाप्सरास्तुताः दृष्ट्वा तु राजा तं प्रीतः दृष्ट्वा तु राजा तां प्रीतः प्रलापान् कुरुते बहून् आयाहि तिष्ठमनसा घोरे वचसि तिष्ठहे एवमादीनि सूक्ष्माणि परस्परमभाषत उर्वशी त्वब्रवीच्चैलं सगर्भाहं त्वया प्रभो संवत्सरात् कुमारस्ते भविता नव संशयः निशामे कान्तो वै राजा ह्यवसत्तुत्तया सह सम्प्रहृष्टो जगामाथ स्वपुरन्तो महायशाः गते संवत्सरे राजा उर्वशे पुनरागतम् उषित्वा तु तया सार्धम् एकरात्रम् महामनाः कामार्तश्च ब्रवीद्दीना भव नित्यम् अमेति वै
उर्वश्यथा ब्रवीचैलं गंधर्वास्ते वरं ददुः तम्ब्रणेश्व महाराज ब्रूहि चैत्तांस्त्वमेव हि व्रणे नित्यं हि सालोक्यं गंधर्वाणां महात्मनां तत्युक्त्वा वरं वव्रे गंधर्वाश्च तथास्त्विति स्थालीमग्ने पूरयित्वा गंधर्वाश्च तमब्रुवन् अनेन इष्ट्वा लोकन्तं प्राप्स्यसि त्वं नराधिप तमादाय कुमारन्तो नगरायोपचक्रमे निक्षिप्य तमरण्याञ्च सपुत्रन्तो गृहं ययौ पुनराधाय दृश्याग्नेम् अश्वत्थं तत्र दृष्टवान् समीपतस्तु तं दृष्ट्वा अश्वत्थं तत्र विस्मितः गन्धर्वेभ्यस्तथाख्यातुम् अग्निनागां गतस्तु सः श्रुत्वा तमर्थ महिलम् अरणिं तु समादिशत् श्रुत्वा तमर्तमशिलम् अरणिं तु समादिशत् अश्वत्थाधरणिं कृत्वा मतित्वाग्निं यथाविधि तेनेष्ट्वा तु सलोकं नः प्राप्स्यसि त्वं नराधिप मथित्वाग्निं त्रिधा कृत्वा ह्ययजत्स नराधिपः इष्ट्वा यज्ञैर्बहुविधैर्गतस्तेषां सलोकतां वासाय च स गन्धर्वस्त्रेतायां स महारथः एकाग्निपूर्वमासीद्वै ऐलं स्त्रीं स्थानकल्पयत् एवं प्रभावो राजासीत् दैलस्तो द्विजसत्तमाः देशे पुण्यत्तमे चैव महर्षिभिरलङ्कृते राज्यं स कारयामास प्रयागे पृथिवीपतिः उत्तरे यामुने तीरे प्रतिष्ठाने महायशाः तस्य पुत्रा बभूर्हि षडिन्द्रोपमतेजसः गन्धर्वलोके विदिता आयुर्दीमानमावसुः विश्वायुश्च शतायुश्च गतायुश्चोर्वशीसुताः अमावसोस्तु वैजातो भीमो राजात विश्वचेत् श्रीमान् भीमस्य दायादो राजासीत् काञ्चनप्रभः विद्वांस्तु काञ्चनस्यापि सुहोत्रो भोन्महाबलः सुहोत्रस्याभजह्नुः केशिका गर्भसम्भवः प्रतिगत्य ततो गङ्गा विततो यज्ञकर्मणि प्लावयामास तं देशं भाविनोर्तस्य दर्शनात् गङ्गया प्लावितं दृष्ट्वा यज्ञवाटं समन्ततः सौहोत्रिर्वरदक्रुद्धो गङ्गां संरक्तलोचनः अस्य गङ्गे वलेपस्य सद्य फलमवाप्नुहि एतत्ते विफलं सर्वं पीतमम्भ करोम्यहम्
राजर्षिणा ततपेतां गंगां दृष्ट्वा सुरर्षयः उपनिन्युर्महाभागा दुहितृत्वेन जह्नवीं यौवनाश्वस्य पौत्रीं तु कावेरीं जह्नोरावहत् युवनाश्वस्य शापेन गङ्गायेन विनिर्ममे कावेरीं सरितां श्रेष्ठां जह्नुभार्यामनिन्दिताम् जह्नोश्च दयितं पुत्रं सुहोत्रं नाम धार्मिकम् कावेर्यां जनयामास अजकस्तस्य चात्मजः अजकस्य तु दायादो बलाकाशो महायशाः बभूवश्च गयशीलः कुशस्तस्यात्मज स्मृतः कुशपुत्रा बभूवश्च चत्वारो वेदवर्चसः कुशाश्व कुशनाभश्च अमूर्तारयशो वसुः कुशस्तम्भस्तपस्तेपे पुत्रार्थी राजसत्तमः पूर्णे वर्षसहस्रे वै शतक्रतुमपश्यत् तमुग्रतपसं दृष्ट्वा सहस्राक्ष पुरन्दरः समर्थपुत्रजनने स्वयमेवास्य शाश्वतः पुत्रत्वं कल्पयामास स्वयमेव पुरन्दरः धाधीर्णामा भवत्पुत्रः कौशिकपाकशासनः पौरुकुत्सा भवद्भार्या धाधिस्तस्याम जायत पूर्वं कन्या महाभागां नाम्ना सत्यवतीं शुभाम् तां गाधिपुत्रकाव्याय रुचिकाय ददौ प्रभुः तस्यां पुत्रस्तु वै भर्ता भार्गवो भृगुनन्दनः पुत्रार्थे साधयामास चरुं गाधिस्ततैव च तथा चाहूय सुधृते रुचिको भार्गवस्तदा उपयोज्यश्चरुरयं त्वया मात्रा च ते शुभे तस्यां जनिष्यते पुत्रो दीप्तिमान् क्षत्रियर्षभः अजेय क्षत्रियैर्युद्धे क्षत्रियर्षभसूदनः तवापि पुत्रं कल्याणे धृतिन्तं तपोधनम् समात्मकं द्विजश्रेष्ठं चरुरेष विधास्यति एवमुक्त्वा तु तां भार्यां रुचिको भृगुनन्दनः तपस्याभिरतो नित्यम् अरण्यं प्रविवेशः गाधिस्तदारस्तु तदा रुचिकाश्रममभ्यगात् तीर्थयात्रा प्रसङ्गेन सुतां द्रष्टुं नरेश्वरः चरुद्वयं गृहीत्वा तु ऋषे सत्यवती सदा भर्तुर्वचनमव्यग्रा हृष्टा मात्रेण्यवेदयत् माता तु तस्यै दैवेन दुहित्रे स्वं चरुं ददौ तस्याश्चरुमत्ताज्ञानात् आत्मनसा चकारः अतः सत्यवति गर्भं क्षत्रियान्तःकरं शुभम् धारयामास दीप्तेन वपुषा घोरदर्शना संरुचिकस्ततो दृष्ट्वा योगेनाप्यनो मृष्य च तदा ब्रवीत् द्विजश्रेष्ठः स्वां भार्याम्बरवर्णिनीं
मातुस्तिध्यति ते भद्रे चरुव्यत्यास हेतुना जनिष्यति पुत्रस्ते क्रूरकर्माति दारुणः माता जनिष्यते वापि तथा भूतं तपोधनम् विश्वं हि ब्रह्म तपसा गया तत्र समर्पितम् एवमुक्ता महाभागा भर्त्रा सत्यवती तदा प्रसादयामास पतिं सुतो मे निदृशो भवेत् भ्रमणापसदस्त्वन्य इत्युक्तो मुनिरब्रवीत् नैष संकल्पितकामो मया भद्रे तथा त्वया उग्रकर्मा भवेत् पुत्रः पितुर्मातुश्च कारणात् पुनस्सत्यवति वाक्यम् एवमुक्ता ब्रवीदिदम् इच्छन् लोकानपि मुने सृजेथा किं पुनःसुतम् समात्मकमृजुं भर्तः पुत्रं मे दातुमर्हसि काममेवं विदः पुत्रो मम स्यात्तु वद प्रभो मय्यन्यथा न शक्यं वै कर्तुमेव द्विजोत्तम ततः प्रसादमकरोत् सत्तस्यास्तपसो बलात् पुत्रे नास्ति विशेषो मे पौत्रे वा वरवर्णिनि त्वया यथोक्तं वचनं तथा भद्रे भविष्यति तस्मात् सत्यवति पुत्रं जनयामास भार्गवम् तपस्यभिरतन्दान्तं जमदग्ने शमात्मकम् मृगोश्चरो विपर्यासे रौद्रवैष्णवयो पुरा यमानात् वैष्णवस्याग्नेर्जमदग्निरजायत विश्वामित्रं तु दायादं गादिकुशिकनन्दनः प्राप्य ब्रह्मर्षि सहितो जगाम ब्रह्मणावृतः सा हि सत्यवती पुण्या सत्यव्रतपरायणा कौशिकीति समाख्याता प्रवृत्तेयं महानदी परिसृता महाभागा कौशिकी सरिताम्बरा इक्ष्वाकुवंशे त्वभव सुवेणुर्नाम पार्थिवः तस्य कन्या महाभागा कामली नाम रेणुका रेणुकायान्त कामल्यान्तपो धृते समन्वितः आर्चेको जनयामास जमदग्ने सुदारुणम् सर्वविद्यान्तगं श्रेष्ठं धनुर्वेदस्य पारगम् रामं क्षत्रियहन्तारं प्रदीप्तमिव पावकम् और्वस्यैव मृचिकस्य सत्यवत्यां महामनाः जमदग्निस्ततो वीर्याज्ञे ब्रह्मविदाम्बरः मध्यमश्च शुनशेफः शुनपुच्छकनिष्टकः विश्वामित्रस्तु धर्मात्मा नाम्ना विश्वरथस्मृतः यज्ञे भृगुप्रसादेन कौशिकाद्वंशवर्धनः विश्वामित्रस्य पुत्रस्तु शुनशेफो भवन्मुनिः हरिश्चन्द्रस्य यज्ञे तु पशुत्वे नियुक्तः स वै देवैर्दत्त स वै यस्माद्देवरातस्ततोऽभवत्
विश्वामित्रस्य पुत्राणां शृण शेफोग्रजस्मृतः मधुच्छन्दो नयश्चैव कृतदेवो ध्रुवाष्टकौ कच्छपूरणश्चैव विश्वामित्रसुतास्तु वै तेषां गोत्राणि बहुधा कौशिकाणां महात्मनां पार्थिवा देवरातश्च याज्ञवल्क्या समर्षणाः उदुम्बरा उदुम्लानास्तारकायममुञ्चताः लोहिन्यो रेणवश्चैव तथाकारी शवस्मृताः बभ्रव पाणिनश्चैव ध्यावजप्यास्तथैव च शालावत्या हिरण्याक्षाः स्यङ्कृता गालवास्मृताः देवलायामदूताश्च शालङ्कायन भाष्कलाः ददाति भादराश्चान्ये विश्वामित्रस्य धीमतः ऋष्यन्तरविवाङ्ग्यास्ते बहवः शौशिका स्मृताः कौशिका सोश्रुमाश्चैव तथान्ये सैदवायनाः पौरोरवस्य पुण्यस्य ब्रह्मर्षे कौशिकस्य तु दृषद्वते सुतश्चापि विश्वामित्रात्तताष्टकः अष्टकस्य सुतो यो हि प्रोक्तो जह्नो गणो मया ऋषय ऊचुः किं लक्षणेन धर्मेण तपसेह श्रुतेन वा ब्राह्मण्यं समनुप्राप्तं विश्वामित्रादिभिर्नृपैः येन योनाभिधानेन ब्राह्मण्यं क्षत्रियागताः विशेषं ज्ञातुमिच्छामि तपसा दानतस्तता एवमुक्तस्ततो वाक्यम् अब्रवीदिदमर्तवत् अन्यायोपगतैर्द्रव्यैरहृत्य यजने धिया धर्माभिकाङ्क्षे यजते न धर्मफलमश्नुते धर्मं चैतं समाख्याय पापात्मा पुरुषाधमः ददाति दानं विप्रेभ्यो लोकानां दम्भकारणात् जपं कृत्वा तथा तीव्रं धनलोभान्निरङ्कुशः रागमोहान्वितो ह्यन्ते पावनार्थं ददाति यः तेन दत्तानि दानानि अफलानि भवन्त्युत तस्य धर्मप्रवृत्तस्य हिंसकस्य दुरात्मनः एवं लब्ध्वा धनं मोहा दधतो यजतश्च सक्लिष्टकर्मणो दानं न तिष्ठति दुरात्मनः न्यायागतानां द्रव्याणां तीर्थे सम्प्रतिपादनं कामाननभिसन्धाय यजते च ददाति च सद्धानफलमाप्नोति तच्च दानं सुखोदयम् दानेन भोगानाप्नोति स्वर्गं सत्येन गच्छति तपसा तु सुतप्तेन लोकान् विष्टव्य तिष्ठति विष्टव्य सतो तेजस्वी लोकेष्वानन्त्यमश्नुते दानाश्रेयंस्तथा यज्ञो यज्ञाश्रेयस्तथा तपः सन्न्यासस्तपसश्रेयांस्तस्माज्ञानं गुरुस्मृतम् श्रूयन्ते हि तपःसिद्धाः क्षात्रोपेता द्विजातयः
विश्वामित्रो नरपतेर मान्धाता संकृति कपिः कपेश्च पुरो कुत्सश्च सत्यश्चान्द्रुः वान्द्रुतोः आर्ष्टिक्षेणो मीढश्च भागान्योन्यस्ततैव च कक्षेवश्चैव शिजयस्तथान्ये च महारथाः रथितरश्च रुन्दश्च विष्णुवृद्धादयो नृपाः क्षात्रोपेता स्मृता हेते तपसा ऋषितङ्गताः एते राजर्षयः सर्वे सिद्धिं सुमहतिङ्गताः अत ऊर्ध्वं प्रवक्ष्यामि अयोर्वंशं महात्मनः इति श्रीमहापुराणे वायुप्रोक्ते चन्द्रवंशकीर्तनं नामो न त्रिंशोऽध्यायः।